ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे त्रयस्त्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयस्त्रिंशे पाठे सर्वादौ वयं सूत्रं पठितवन्तः नखमुखात् संज्ञायाम् इति। अस्य सूत्रस्य अर्थः दृष्टः। ङीष् न स्यात् अर्थात् नखान्तात् मुखान्तात् च शब्दात् संज्ञायां गम्यमानायां ङीष् न भवति इति दृष्टम्। शूर्पणखा इति उदाहरणं तत्र साधितं। टाप् प्रत्ययः एव अत्र भवति, ङीष् न भवति एतत् सूत्रनिषेधकारणात्। तदनन्तरम् अग्रे गौरमुखा इति मुखान्तस्य उदाहरणं दृष्टं। ततः प्रत्युदाहरणं तत्र ताम्रमुखी कन्या इति दृष्टम्। अत्र संज्ञा गम्यमाना न भवति इति कृत्वा ङीष् भवति इति उक्तम्। ततः दिक्पूर्वपदां ङीप् इति सूत्रम् अस्माभिः पठितम्। अस्य अर्थः दृष्टः। दिक्पूर्वपदात् स्वाङ्गान्तात् प्रातिपदिकात् परस्य ङीषः ङीबादेशः स्यात् इति अस्य सूत्रस्य अर्थः दृष्टः। ततः तत्र प्राङ्मुखी इति उदाहरणं साधितं। दिक्पूर्वदत्तं तस्य अस्ति इति कृत्वा तत्र ङीष् भवति। ङीषः ङीबादेशः भवति। ङीषः ङीबादेशस्तु तत्र अन्यत्र सन्नियमनं भवतु अनिष्टानि रूपाणि यथा न सिद्ध्येयुः तदर्थं तत्र उक्तं व्याख्यायां न च स्वतन्त्रः ङीबेव विधीयताम् इति वाच्यं। तथा सति प्राग्गुल्भा इत्यादावपि असंयोगो वधाति इति निषेधं बाधित्वा ङी प्रसङ्गात् इति तत्र उक्तम्। ततः तत्र वाहः इति अग्रिमं सूत्रं पठितं। वाहन्तात् प्रातिपदिकात् ङीष् स्यात् इति तस्य अर्थः दृष्टः। तत्र ङीष् एव अनुवर्तते न तु ङीप् इत्यपि इति अस्माभिः लक्षितम्। तस्मात् दित्यौहि इति रूपं साधितं। तत्र दित्यवाट् च मे दित्यौहि च मे इति। लोके अपि प्रयोगः सम्भवति इति व्याख्यादिषु अभिप्रायः ज्ञातः। ततः सख्यशिश्वीति भाषायाम् इति सूत्रं पठितं। तत्र सखी अशिश्वी इति शब्दद्वयं भाषायां वेदे च ङीषन्ततया निपात्यते इति तत्र अस्माभिः पठितं। तत्र उक्तम् इति शब्दः प्रकारे भाषायाम् इत्यस्य अनन्तरं द्रष्टव्यः। तेन छन्दस्यपि क्वचित् नाम विशेषेण अत्र व्याख्यानेन छन्दस्यपि क्वचित् भवति, सर्वत्र तु न भवति। अतः अशिश्वी इति रूपं भवति। सखी अशिश्वी इति रूपद्वयं साधितं। वेदे तावत् आधेनवो धुनयन्तामशिश्वीः इति च रूपं तत्र अस्माभिः साधितं। ततः अनन्तरं जातेरस्त्रीविषयादयोपधात् इति सूत्रम् अस्माभिः पठितं, पठ्यमानं च वर्तते। तत्र सूत्रस्य अर्थः दृष्टः। जातिवाची यत् न जातिवाची यत् न च स्त्रियां नियतं भवेत् तद्, एवं खलु
नित्यस्त्रीलिङ्गः शब्दः सः नापेक्षितः। एवं किल? अयोपधं नाम योपधत्वं तस्य शब्दस्य न स्यात्। तादृशात् नाम ततः स्त्रियां ङीष् स्यात्। स्त्रीत्वविवक्षायां ङीष् इति प्रत्ययो भवति इति भावः इति सूत्रस्य अर्थः दृष्टः। इदानीं तत्र प्रकृतसूत्रस्य अग्रे वृषली, औपगवी, कठी, कलापी इत्यादीनि उदाहरणानि साधयिष्यन्ते। तानि उदाहरणानि तावता साधयितुम् अस्माभिः न शक्यन्ते स्वविवेकेन यावत्पर्यन्तं का नाम एषा जातिः इति एषः विषयः स्पष्टतां न गच्छेत्। अस्य विषयस्य स्पष्टता आदौ अपेक्षिता। तदर्थम् इदानीम् अग्रे ग्रन्थकारः जातिं बोधयन् अस्ति। नाम अस्माकं व्याकरणशास्त्रे जातिः नाम का इति एकस्याः कारिकायाः व्याख्यानेन सः अग्रे प्रतिपादयिष्यति। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः एवम् आसन्। ननु यदि नित्यम् एकम् अनेकानुगतं सामान्यम् इति तार्किकोक्ता जातिः तर्हि शुक्लादिगुणस्य नित्यैकत्वपक्षे शुक्ला इत्यादौ अतिव्याप्तिः, औपगवी, कठी इत्यादौ अव्याप्तिश्च, सवर्णेभ्यः सवर्णास्तु जायन्ते हि सजातयः इत्यादि समृत्य जननेन यत् प्राप्यते ब्राह्मणत्वादि सा जातिश्चेत् युवत्वादौ अव्याप्तिः। तथा हि युवतीतरा इत्यत्र जातेश्च इति पुंवत्वनिषेधः न स्यात् इति चेत् न। नाम एवं रीत्या अत्र न शङ्कनीयं। यतोहि प्रकृते नाम प्रकृतशास्त्रे जातेः विशिष्टं किञ्चन लक्षणं कृतं वर्तते। तल्लक्षणम् अस्माभिः अत्र अवगन्तव्यं, येन यदि क्वचित् तत्र अव्याप्तिः वा अतिव्याप्तिः वा लभ्यमाना वर्तते, तस्याः नाम तादृशस्य दोषस्य निवारणं यथा स्यात् इति एतावान् विषयः गते पाठे अस्माभिः श्रुतः। अयं तत्र त्रयस्त्रिंशः पाठः आसीत्। अधुना तावत् स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे चतुस्त्रिंशः पाठः अग्रे आरब्धो भवति। अतः इदानीं वयं चतुस्त्रिंशस्य पाठस्य आदौ अग्रे पठामः। आकृतिलक्षणपरां कारिकाम् आदौ अत्र पठामः। आकृतिग्रहणा जातिः लिङ्गानाञ्चन सर्वभाक् सकृदाख्यातनिर्ग्राह्या गोत्रञ्च चरणैः सह इति भाष्योक्तत्रिविधजातेर्विवक्षितत्वात् इति अभिप्रेत्य भाष्योक्तत्रैविध्यं प्रपञ्चयति इति। नाम त्रयः प्रकाराः जातेः उक्ताः वर्तन्ते भाष्ये। सम्यक् एतया कारिकया तत् क्रमशः कथयन् अस्ति। आदौ नाम जातेः लक्षणं कथयन् अस्ति। कथयति, प्रपञ्चयति नाम विवृणोति। आकृतिग्रहणा जातिरिति इति प्रथमेति शेषः। यथा स्वाङ्गं त्रिधा पठितं खलु अस्माभिः, अद्रवं मूर्तिमत् स्वाङ्गं, तद्वत्
जातिः अपि त्रिधा भवति। प्रथमेति नाम प्रथमः एषः प्रकारः आकृतिग्रहणजातिः इति। समीचीनं। तत्र कथयति आकृतिः अवयवसन्निवेशविशेषः इति। अर्थात् तत्र अवयवानां मेलनेन निर्मितः एकः समूहविशेषः। अवयवसन्निवेशविशेषः नाम अवयवानां सन्निवेशः यत्र भवति, सन्निवेशः नाम समवायविशेषः, समूहविशेषः वा यः भवति सः आकृतिः इत्युच्यते। ग्रहण इत्युक्तं खलु, आकृतिग्रहण तर्हि कोऽर्थः कथयति, गृह्यते अनेन इति ग्रहणं व्यञ्जकं, व्यञ्जकं नाम प्रतिपादकम् अथवा स्फोरकं, करणे ल्युट् नाम करणे ल्युट् प्रत्ययः अत्र वर्तते, ग्रहणम् इत्यत्र सामान्येन नपुंसकं। तर्हि कथम् आकृतिग्रहण इति पदम् इति चेत् तत् कथयति अग्रे, आकृतिः ग्रहणं यस्याः इति विग्रहः। आकृतिः ग्रहणं यस्याः नाम आकृत्या गृह्यते, या सा जातिः भवति इति कथयति। उपसर्जनत्वात् ढण इति ङि पुनः नाम ङि प्रत्ययः न भवति, उपसर्जनत्वात् अतः टावेव भवति, आकृतिग्रहण इत्येव भवति इति भावः। ततः कथयति फलितमाः अनुगतेति। तर्हि आकृतिग्रहणाजातिः इत्यस्य कः विग्रहः दृष्टः, सः ज्ञातः खलु। आकृतिः गृह्यते यया अथवा आकृतिः गृह्यते अनया सा जातिः। समीचीनम्। एतम् इतोपि नाम स्पष्टतया कथयन्नस्ति, अथवा एतद् एवमपि शब्दान्तरैः अवगन्तुं शक्यते इति कथयति। किम्? अनुगतसंस्थानव्यङ्ग्या इति। तत्र अनुगतसंस्थानव्यङ्ग्या अर्थात् कथयति सर्वासु घटादितत्तद्व्यक्तिषु, सर्वासु घटादितत्तद् नाम तत्र घटाः भवन्ति, तत्र यावन्तः घटाः वर्तन्ते, एकः वा द्वौ वा 10 वा 100 वा 1000 वा, तत्र तत्तद्व्यक्तिषु नाम सर्वासु अपि व्यक्तिषु एकरूपतत्तदाकारव्यङ्ग्याः इति यावत् एकेन रूपेण विराजते। बह्वीषु आकृतिषु अपि बह्वीषु व्यक्तिषु अपि समानरूपेण विद्यते या सा जातिः इति भावः। एवं खलु अनुगतसंस्थानव्यङ्ग्या इति नाम संस्थानेषु समानरूपेण या व्यङ्ग्या भवति इति। अनुगता भवति संस्थानेषु, तत्र यद्यपि अनुगतसंस्थान इत्यनयोः उभयोः अपि अर्थः यथावत् न लिखितः, तथापि तत्र प्रकारान्तरेण शब्दान्तरैः स्पष्टीकुर्वन् अस्ति किं व्याख्याता, सर्वासु
घटादि तत्तद्व्यक्तिषु एकरूपतत्तदाकारव्यङ्ग्या इति यावत् इति। घटादिपदार्थाः ये वर्तन्ते तेषु सर्वेषु अपि एकरूपेण विद्यमानः यः आकारः तादृश आकारेण अभिव्यञ्जिता भवति या, ज्ञाता भवति या, सा जातिः इति भवति। तत्र सर्वेषु घटेषु अनुगतम् अथवा सर्वेषु पदार्थेषु अनुगतं भवति संस्थानं नाम आकारविशेषः। तेन आकारविशेषेण व्यङ्ग्या या भवति, अभिव्यज्यते या, सा जातिः इति वा अत्र अवगन्तव्यम् इति अहं चिन्तयामि। यद्यपि अस्य अनुगत इति वाक्यस्य शब्दान्तरैः व्याख्यात्र विवरणम् उक्तं वर्तते। अनुगतं नाम किं, संस्थानं नाम किम् इति न उक्तवान् अस्ति स्पष्टतया। अतः तद् विवरणं यद् कृतं वर्तते तद् विवरणं पुरस्कृत्य तेषां शब्दानाम् अयमर्थः स्यात्, अनुगतशब्दस्य अयमर्थः, संस्थानशब्दस्य अयमर्थः इति वा अत्र अस्माभिः प्रसङ्गवशात् अथवा विवरणवाक्यवशात् विवरणवाक्यं पठित्वा ज्ञातव्यं स्यात्। अग्रे कथयति, गृह्यते इति कर्मणि ल्युट्। पूर्वं किमुक्तं, गृह्यते अनेन इति ग्रहणं, करणे ल्युट् इत्युक्तं खलु, आकृतिग्रहण इत्यत्र। अधुना कथयति गृह्यते इति कर्मणि ल्युट्, आकृत्या ग्रहण। आकृतिग्रहण इति तु न व्याख्येयं, नाम एवं रीत्या व्याख्यानं न कर्तव्यम्। यदि एवं व्याख्या क्रियेत तर्हि टिड्ढाण इति ङीप्रसङ्गात्, नाम तर्हि ग्रहण इति शब्दस्य ल्युडन्तस्य गौणत्वं न स्यात्, मुख्यत्वमेव स्यात्, नाम अनुपसर्जनत्वमेव स्यात्। अनुपसर्जनत्वात् ङीप् स्यात्, तर्हि आकृतिग्रहणी जातिः इति वक्तव्यं भवेत्। एवं खलु। तत्र उदाहरति तटीति इति। एवं खलु। तटी इति उदाहरणं कथयति अग्रे, तटं त्रिषु इत्यमरः, नाम त्रिषु लिङ्गेषु भवति। कथयति जलसमीपप्रदेशः आकृतिविशेषविशिष्टस्तटः। एवं खलु। जलस्य समीपे भूभागविशेषः, तस्य आकृतिः काचित् भवति। आकृतिविशेषविशिष्टः नाम आकृतिविशेषेण विशिष्टः, आकृतिविशेषेण सहितः भवति तटः। कथयति अतस्तटत्वम् आकृतिव्यङ्ग्यत्वात् जातिः, आकृत्या व्यज्यते किं तटत्वम्, अतः तटत्वं जातिः। कथयति अतस्तटशब्दस्य वाचित्वात्, अतः तटशब्दः यः वर्तते सः जातिवाचकत्वं भजते। जातिवाचित्वात् अनियत स्त्रीलिङ्गत्वात्, नाम नित्ये स्त्रीलिङ्गे भवति तटशब्दः इति तु नास्ति खलु। अयोपधत्वाच्च, तटशब्दः योपधोऽपि नास्ति, अयोपधः एव अस्ति। ङीष् इति भावः, ङीष् इति प्रत्ययो भवति इति भावः। एवं खलु। कथयति युवत्वादिकमपि आकृतिव्यङ्ग्यत्वात् जातिरेव। वा न वा? युवत्वम् एवं खलु, तत्रापि आकृतिव्यङ्ग्यत्वं भवति, अतः जातिः भवति। अनेन कथयति प्रथमलक्षणेन अनुगताकारप्रत्ययसिद्धः तटत्वादिजातिः उक्ता। एवं खलु, नाम आकृतिग्रहण, आकृतिः गृह्यते अनया, सा जातिः इति जातिः उक्ता। अग्रे कथयति नन्वेवं सति वृषलत्वादीनां जातित्वं न स्यात्। एवं खलु। वृषलः नाम शूद्रविशेषः,
जातित्वं न स्यात्। कथयति कुतः? तदवयवसन्निविशेषस्य ब्राह्मणादिसाधारणत्वेन वृषलत्वादीनां तद्व्यङ्ग्यत्वाभावात् इत्याशङ्क्याः इति। एवं खलु, नाम यदि प्रथमं रूपं प्रथमं जातेः लक्षणं स्वीकुर्याम, आकृतिग्रहणजातिः, तथा चेत् तत्र वृषलत्वादिनां जातित्वं न स्यात्। कुतः? यतोहि तदवयव सन्निवेशस्य, नाम वृषले ये अवयवाः भवन्ति तेषु अवयवानां यः सन्निवेशः भवति तत्सन्निवेशस्य ब्राह्मणादिसाधारणत्वेन तादृशाः अवयवाः तु ब्राह्मणेषु अपि भवन्ति एव। कथयति वृषलत्वादिनां तत्तद्व्यङ्ग्यत्वाभावात्। खलु, वृषलत्वं यद्भवति तेषां तद्व्यङ्ग्यत्वाभावात्, नाम वृषलत्वाङ्गैः अथवा वृषलावयवैः ब्राह्मणावयवानां व्यङ्ग्यत्वं न भवति कथयति इत्याशङ्क्याः। न भवति इति कृत्वा जातित्वं न स्यात्, वृषलशब्दस्य जातित्वं न स्यात्। अतः आह किमाह? लिङ्गानाञ्चन सर्वभाक् सकृदाख्यातनिर्ग्राह्यः अन्या जातिरिति शेषः। मूले उक्तं खलु, लिङ्गानाञ्च सर्वभाक् सकृदाख्यातनिर्ग्राह्यः इति द्वितीयं जातिलक्षणम् इदं भवति। एवं खलु, कथयति लिङ्गानामिति कर्मणि षष्ठी सर्वाणि लिङ्गानि न भजते इत्यर्थः। एवं खलु, नाम यत् सर्वेषु लिङ्गेषु प्रवृत्तः न भवति शब्दः, स्त्रीलिङ्गे अपि भवेत्, पुल्लिङ्गे अपि भवेत्, नपुंसकलिङ्गे अपि भवेत् इति न। तादृशः शब्दः कथयति असमर्थसमासः आर्षः इति। लिङ्गानाञ्चन सर्वभाक् इति, नाम सर्वाणि लिङ्गानि न भजते। सर्व इत्यस्य अन्वयः यद्यपि लिङ्गानाम् इत्यत्र वर्तते, तथापि भाक् इत्यनेन सह समासः कथं? सामर्थ्यं नास्ति। अस्य सामर्थ्यस्य विषये समासप्रकरणे वयं पठिष्यामः। अतः असमर्थसमासः अत्र यः वर्तते सोऽयं समासः आर्षः वर्तते इति। इत्यस्ति। कथयति सकृत् इत्यतः पूर्वम् एकस्यां व्यक्तौ इति शेषः। अग्रे उक्तं खलु सकृदाख्यातनिर्ग्राह्य, नाम एकस्यां व्यक्तौ सकृत् आख्यातेन निर्ग्राह्य या भवति। व्याख्याता कथयति आख्यात इति भावे क्तः। आख्यातशब्दे अत्र भावे क्तप्रत्ययः भवति। अत्र आख्यातशब्दस्य उपदेश इत्यर्थः, उपदेशः इत्यर्थः इत्युच्यते। अग्रे कथयति निर्ग्राह्य व्यक्त्यन्तरे उपदेशं विनापि सुगमा इत्यर्थः। नाम व्यक्त्यन्तरे उपदेशं विनापि सुगमा सकृत् आख्यातनिर्ग्राह्य, आख्यातेन निर्ग्राह्य इति भावः। निरित्युपसर्गवशात् निर्ग्राह्य इत्यनन्तरम् अन्या जातिः इति शेषः। एवं खलु, नाम तत्र एकं तु किमुक्तं लिङ्गानाञ्च न सर्वभाक्, नाम सर्वेषु लिङ्गेषु तस्य प्रवृत्तिः न भवति तादृशशब्दविशेषस्य। सकृत् आख्यातनिर्ग्राह्य
सकृत उपदेशेन यस्य ज्ञानम् अन्यत्रापि भवति, अन्यत्र क्व भवति इति उदाहरणेन स्पष्टीभविष्यति। सापि एका जातिः वर्तते। जातेः अन्यः द्वितीयम् इदं लक्षणं भवति। फलितमाह नाम एतं विषयम्, एतं द्वितीयं जातिलक्षणम् इतोपि स्पष्टीकुर्वन्नस्ति ग्रन्थकारः। असर्वेति एकस्यामिति मूले उक्तं खलु। असर्वलिङ्गत्वेन नास्ति तत्र, त्वे इत्येव वर्तते। न इति अपसारणीयं ततः असर्वलिङ्गत्वे इति सति, असर्वलिङ्गत्वे सति एकस्यां व्यक्तौ नाम असर्वलिङ्गत्वे सति सर्वेषु लिङ्गेषु न भवति तत्। एकस्यां व्यक्तौ कथनात्, व्यक्त्यन्तरे कथनं विनापि सुग्रहा जातिः। नाम व्यक्त्यन्तरे कथनं न क्रियते चेदपि व्यक्त्यन्तरस्यापि तत्र ग्रहणं भवति। सुग्रहा नाम सरलतया ग्रहणं भवति यस्याः, सापि जातिः भवति इति लक्षणान्तरं व्याख्याता कथयति। एकस्यां व्यक्तौ वृषल इत्युपदेशात् व्यक्त्यन्तरे तदुपदेशं विनापि सुगमा इति यावत् लक्षणान्तरं नाम जात्यन्तरमित्यर्थः इति जातेः द्वितीयः प्रकारः व्याकरणशास्त्रे। कथयति अन्यथा उक्ततटत्वादिजातेः एव आकृतिग्रहणाजातिः इत्युक्तलक्षणात् अन्यतिदं लक्षणम् इति स्यात्। न हीदं युज्यते तटस्य सर्वलिङ्गत्वात्। एवं खलु। तट इत्यस्य जातित्वं यथा आकृतिग्रहणजातिः इति अस्माभिः गृहीतं, तत्र इदं लक्षणं न युज्यते स्म। कुतः? तत्तु सर्वलिङ्गी भवति। एतेन द्वितीयेन लक्षणेन तु सर्वलिङ्गत्वं नापेक्षितम्। एवं खलु इति द्वितीयं लक्षणम्। इदम् उदाहरणेन इतोपि स्पष्टीभविष्यति। वृषली इत्यस्ति। एवं खलु। तर्हि तत्र उच्यते वृषलत्वं ह्यसर्वलिङ्गं मानव। वृषलत्वं यद् भवति तत् सर्वेषु लिङ्गेषु भवति इति नास्ति। हि असर्वलिङ्गं। कुतः? नपुंसकत्वाभावात्। नपुंसके वृषलत्वं न भवति। कथयति एकस्यां व्यक्तौ वृषलत्वे उपदिष्टे सति तदपत्यसहोदरादिषु तदुपदेशं विना तस्य सुग्रहत्वात्। एवं खलु। एकस्यां व्यक्तौ वृषलत्वम् उपदिष्टं, वृषलत्वं यदि कथितं तर्हि तस्य अपत्यं यद् वर्तते, सहोदरः च यः वर्तते, तेषु अपत्यसहोदरादिषु तदुपदेशं विनापि नाम वृषलत्वस्य उपदेशः कथनम्, उपदेशो नाम कथनं न क्रियते चेदपि वृषलत्वस्य सुगमत्वम् अथवा सुग्रहत्वं भवति इति भावः। कथयति सुग्रहत्वात् सकृदाख्यातनिर्ग्राह्यं च इति भावः इति। एवं खलु। अतः वृषली इति तत्र उच्यते। शूद्रजातौ विद्यमाना काचित् स्त्री इति भावः। कथयति ब्राह्मणत्वं तु पुत्रपौत्रादौ यद्यपि न सुगमं मानव। ब्राह्मणात् क्षत्रियायाम् उत्पन्नस्य ब्राह्मणत्वाभावात् तथापि पित्रादौ सुगममेव। एवञ्च क्षत्रियत्वं वैश्यत्वं च तत्पित्रादौ सुग्रहं। नाम ब्राह्मणत्वं क्षत्रियत्वं, ब्राह्मणत्ववाचकस्य ब्राह्मण इत्येतस्य, क्षत्रियत्ववाचकस्य क्षत्रिय इत्येतस्यापि जातित्वम् एवं रीत्या गृह्यते। वयम् इदं प्रकारान्तरं भवति। एवं खलु। अतः ब्राह्मणी क्षत्री इत्यादिकमपि भवेत् इति भावः। सत्यन्तं किम्? तत्र
किमुक्तम् असर्वलिङ्गत्वे सतीति किमर्थमित्यर्थः नाम असर्वलिङ्गत्वे सति इति लक्षणं यत् सरलीकृत्य उक्तम् अत्र तत्र असर्वलिङ्गत्वे सति इति कुतः उक्तम् इति पृच्छति। शुक्ला इति बलाका इति शेषः नाम विशेष्यं तत्र अध्याहार्यं कथयति गुणे शुक्लादयः पुंसि गुणिलिङ्गास्तु तद्वति इति कोशात् विशेष्यनिघ्नतया त्रिलिङ्गत्वात् असर्वलिङ्गत्वाभावात् शुक्लत्वं न जातिः नाम विशेष्यनिघ्नत्वं भवति विशेषानुसारं एतेषां गुणवाचकानां शब्दानां लिङ्गं भवति अतः जातित्वं शुक्लादिशब्दानां न सम्भवति इति भावः एवं खलु कथयति अवयवसंस्थानव्यङ्ग्यत्वाभावान् न पूर्वलक्षणमपि इति आकृतिग्रहणजातिः इति पूर्वलक्षणमपि तत्र न सङ्गच्छते अतः तेनापि अत्र जातित्वं नास्ति सम्यक् अग्रे पृच्छति सकृदित्यादि किम् सकृदाख्यातनिर्ग्राह्य नाम सकृद् उपदेशेन सुग्रहा इति खलु उच्यते तद् कुतः उच्यते तदेतदर्थमुच्यते देवदत्त इत्यादीनां शब्दानामपि जातित्वं न स्यात् ङीष् उत्पन्नः न स्यात् देवदत्ती इति अनिष्टं रूपं न स्यात् कथयति व्याख्याता संज्ञात्वेन नपुंसकलिङ्गहीनतया असर्वलिङ्गत्वे अपि असर्वलिङ्गत्वमस्ति कुतः संज्ञात्वम् अस्ति कस्यचित् पुंलिङ्गस्य एव संज्ञा देवदत्तः इति कथयति असर्वलिङ्गत्वे अपि न सकृदाख्यातनिर्ग्राह्यत्वमिति भावः सकृदाख्यातनिर्ग्राह्यत्वम् अत्र न भवति अतः कृत्वा अस्य जातित्वं न भवति कथयति अग्रे अनेन द्वितीयलक्षणेन जनननिमित्तकब्राह्मणत्वादिजातिसङ्ग्रहः इति जनननिमित्तकब्राह्मणत्वादिजातिसङ्ग्रहः एतेन द्वितीयेन लक्षणेन क्रियते इति एवं खलु अतः इदमपि जातिलक्षणम् एकं भवति व्याकरणशास्त्रानुसारम् अग्रे कथयति नन्वेवमपि औपगवी कठी इत्याद्यसङ्ग्रहः नाम औपगवी कठी तत्र औपगव कठ इत्येतस्मात् ङीष् अपेक्षितः जातिलक्षणः ङीष् एव अपेक्षितः परन्तु उक्तं यत् द्वयं जातिलक्षणं तदनुसारेण प्रकृते ङीष् प्राप्तो न भवति कथयति इत्याद्यसङ्ग्रहः कठीत्याद्यसङ्ग्रहः असङ्ग्रहो भवति कुतः कथयति औपगवत्वादेः अनुगतसंस्थानव्यङ्ग्यत्वाभावात् सर्वलिङ्गत्वाच्च इत्यतः आह नाम तत्र उक्तं यल्लक्षणद्वयं वर्तते तल्लक्षणद्वयम् अत्र न सङ्गच्छते अतः तृतीयं किञ्चन लक्षणं कर्तव्यं तदर्थं तत्र उच्यते तत्र गोत्रञ्च चरणैः सह इति एवं खलु कथयति जातिरित्यनुषज्यते इति तृतीयं लक्षणं वर्तते तत्र व्याख्याता कथयति गोत्रशब्देन अपत्यं विवक्षितम् एवं खलु अग्रे कथयति न तु पौत्रप्रभृति इति पारिभाषिकं कुतः व्याख्यानात् तत्र तद्धिताधिकारे अग्रे गोत्रसंज्ञा वक्ष्यते अपत्यं पौत्रप्रभृतिगोत्रम् इति वक्ष्यते जीवति वंशे युवा वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इत्यादि पठनवेलायां तत्र अपत्यं पौत्रप्रभृतिगोत्रम् इत्यनेन गोत्रसंज्ञा वक्ष्यते
तन्न अत्र तु गोत्रमित्यनेन अपत्यमेव गृह्यते। सः भेदः तद्धितेषु स्फुटीभविष्यति। कथयति अतएव अनन्तरापत्यप्रत्ययान्ते अवन्तीत्यत्र अवन्ती जातिप्रयुक्तः ङीषिति अनुपसर्जनात् इति सूत्रभाष्यं सङ्गच्छते। अनन्तरापत्ति नाम तत्र जातिलक्षणङीष् यः वर्तते सः अनन्तरापत्यार्थे तत्र सङ्गच्छते। अन्यथा अपत्यं पौत्रप्रभृतिगोत्रम् इति यदि उच्यते तत्र तु अनन्तरापत्यं न गृह्यते। पौत्रप्रभृतेः पौत्रात् प्रभृतेः आरभ्य तत्र यानि अपत्यानि भवन्ति नाम पुत्रस्य पुत्रादयः ये भवन्ति ते तत्र गोत्रसंज्ञकाः भवन्ति इति वक्ष्यते अग्रे। सम्यक्। परन्तु भाष्ये तु तथा न। भाष्ये तु अनन्तरापत्यार्थे एव अवन्ति इत्यत्र जातिप्रयुक्तः ङीष् प्रयुक्तः ङीष् प्रत्ययः प्रयुक्तः वर्तते। अतः भाष्यस्य प्रामाण्यवशात् भाष्यस्य अवन्ति इति प्रयोगवशात् प्रकृतेः अपत्यार्थकः एव गोत्रशब्दः वर्तते, न तु पारिभाषिकः गोत्रशब्दः अपत्यं पौत्रप्रभृतिगोत्रम् इति। एवं खलु। कथयति शब्देन्दुशेखरे तु पारिभाषिकमेव इह गोत्रमिति विवक्षितम् इति प्रपञ्चितम्। ओह्, नागेशभट्टस्तु अपत्यं पौत्रप्रभृतिगोत्रम् इत्येव अत्र कथयति। अस्तु, सः तदीयः अनुसन्धानविषयः अस्माभिः तस्य ग्रन्थे एव पठनीयः। सद्यस्तु अत्र समन्वयनं प्रकृते अनन्तरापत्यार्थे नाम साक्षात् अपत्यं यद्भवति अस्माकं तस्मिन् अर्थे एव अत्र गोत्रशब्दं स्वीकुर्मः। कथयति चरणशब्दस्तु शाखाध्येतरि प्रसिद्धः। गोत्रवाचकस्य शब्दस्यापि जातित्वं भवति, चरणवाचकस्यापि जातित्वं भवति, परन्तु चरणः नाम कः? गोत्रञ्च चरणैः सह इत्युक्तं खलु। नैव, गोत्रम् इति पृथक्तया जातित्वं न भजते, गोत्रं चरणैः सह जातित्वं भजते तद् वक्ष्यते। परन्तु चरणशब्दः कः? कथयति चरणशब्दस्तु शाखाध्येतरि प्रसिद्धः। वेदशाखायाः अध्येत्रर्थे चरणशब्दः प्रसिद्धः। कथयति चरणैः सह गोत्रं जातिः इति लभ्यते। तर्हि कः अर्थः लभ्यते नाम चरणैः सह गोत्रं जातिः इति भवति, नाम चरणैः सह अपत्यं जातिः इति लभ्यते। उदाहरणे इतोपि स्पष्टीभविष्यति। कथयति गोत्रं चरणाश्च जातिरिति यावत्। चरणैः सह गोत्रं जातिः इति, तर्हि गोत्रं चरणाः च इति पृथक्तया उभयोः जातित्वं वर्तते इति चिन्तयामः। गोत्रवाचकस्य जातित्वं चरणवाचकस्य च जातित्वम् इति कथयन्नस्ति। गोत्रं चरणाश्च जातिरिति यावत् इति। अस्तु, उदाहरणे इतोपि स्फुटीभविष्यति विषयः। कथयति यद्यपि अनुगताकारप्रत्ययवेद्या जननविशेषप्रयुक्ता च इति द्विविधा एव जातिः लोके प्रसिद्धा। तत्र गोत्रचरणानान्तरभवति, तथापि अतस्मिन् तच्छब्दस्तद्वाचिषु शब्देषु तत्कार्यार्थः इति अभिप्रेत्य व्याचष्टे अप्रत्ययान्ते इत्यादिना। मूले उक्तं खलु, किमुक्तम्? अप्रत्ययान्तः शाखाध्येत्री वाची च शब्दः जातिकार्यं लभते इत्यर्थः। अप्रत्ययान्तः, ततः पूर्वं किमुक्तं? गोत्रञ्च चरणैः सह। अप्रत्ययान्तः नैव क्षन्तव्यः, अप्रत्ययान्तः इति न अपत्यप्रत्ययान्तः। अपत्यप्रत्ययान्तः शाखाध्येत्री वाची च शब्दः जातिकार्यं लभते, नाम जातिकार्यं प्राप्नोति इति भावः।
ततः पूर्वं व्याख्यातरा किमुक्तं यद्यपि अनुगताकारप्रत्ययवेद्या जननविशेषप्रयुक्ता च इति द्विविधा एव जातिः लोके प्रसिद्धा तत्र गोत्रचरणा नान्तर्भवन्ति गोत्रचरणाः गोत्रवाचकाः चरणवाचकाश्च शब्दाः नान्तर्भवन्ति तथापि अतस्मिन् तच्छब्दः तद्वाचिषु शब्देषु तत्कार्यार्थः अतस्मिन् नाम न तस्मिन् तच्छब्दः यः प्रयुक्तः सः तद्वाचिषु शब्देषु नाम तत्वाचकेषु शब्देषु कार्यार्थः भवति इति अभिप्रेत्य नाम इति न्यायम् अभिप्रेत्य प्रकृते अपत्यप्रत्ययान्तः यः शब्दः वर्तते शाखाध्येतृवाचकश्च यः शब्दः वर्तते तादृशः शब्दः जातिकार्यं लभते यद्यपि अपत्यम् इत्येतस्य जातित्वम् अथवा शाखाध्येतुः जातित्वं न भवति इति भावः परन्तु तद्वाचकः शब्दः जातिवाचकत्वं लभते इति वस्तुतः अत्र अभिप्रायः गोत्रञ्च चरणैः सह इत्यस्य विषयस्य वर्तते इति भावः एवं खलु अग्रे कथयति अपत्यप्रत्ययान्त इत्यादिना तदुक्तमेव गोत्रमुदाहरति गोत्रवाचकस्य शब्दस्य गोत्रवाचकस्य शब्दस्य जातित्वं यदुक्तं नाम अपत्यप्रत्ययान्तत्वं जातिकार्यं लभते इति तस्य उदाहरणं कथयति किम् औपगवीति उपगोः अपत्यम् इत्यर्थे तस्यापत्यम् इत्यणिढ्ढाणै इति ङी बाधित्वा परत्वात् अनेन ङीष् एवं खलु उपगोः अपत्यं स्त्री तस्यापत्यम् अण् प्राप्तः अण् विधीयते उपगु अण् आदिवृद्धिः औपगु अ ओर्गुणः इत्यनेन ऊ स्थाने ओ औपगो अ अवादेशः औपगव् अ औपगव सम्यक् ततः औपगवशब्दः अण्णन्तः अतः स्त्रीत्वविवक्षायां रिड्ढाणद्वयस्य इत्यनेन ङीप् स्यात् परन्तु ङीपं प्रबाध्य परत्वात् तत्र ङीष् प्रत्ययः भवति कुतः ङीष् स्वरे भेदः एवं खलु अत्र पित्प्रयुक्तः स्वरः नापेक्षितः षित्प्रयुक्तः स्वरः एव अपेक्षितः इत्येतदर्थम् अयं प्रयासः अथवा अत्र जातिलक्षण ङीष् विधीयते एवं खलु अग्रे कथयति चरणमुदाहरति कठी इति कथयति कठेन प्रोक्तम् अधियाना इत्यर्थः एवं खलु अत्रापि कठशब्दात् ङीष् भवति कठी इति रूपं सिद्ध्यति कठ इति शाखाविशेषः कठेन प्रोक्तं कठं तत्र प्रोक्तार्थे यः प्रत्ययः भवति तस्य लुक् भवति तद् अस्माभिः अग्रे पठिष्यते अत्रापि कथयन्नस्ति आदौ उदाहरणद्वयं प्रस्तौति कलापि इति कथयति वैशम्पायनान्ते वासिननिबन्धनः णिनिः न कलापेन प्रोक्तं कलापं तद् अधीते तस्मिन् अर्थे णिनि प्रत्ययः कलापि नैव तस्मिन् अर्थे णिनि प्रत्ययः भवति तस्य लुक् भवति कलाप इत्येव अवशिष्यते तस्मात् स्त्रियाङ्गेषु भवति कलापि इति सिद्ध्यति कथयति अग्रे कठचरकाल्लुक् इति तस्य लुक् नाम तेन प्रोक्तम् इत्येतस्मिन् अर्थे कठेन प्रोक्तम् इत्यस्मिन् अर्थे कलापेन प्रोक्तम् इत्येतस्मिन् अर्थे च यः प्रत्ययः अत्र भवति णिनिः इति प्रत्ययः यः आगतः भवति तस्य प्रत्ययस्य कठचरकाल्लुक् इत्यनेन लुक् भवति इति भावः कठ कलाप इत्येव अवशिष्यते कठेन प्रोक्तं कठं कलापेन प्रोक्तं कलापम् इत्येव अवशिष्यते ततः कथयति तदधीते तदवेद इति अग्रे पठिष्यते इत्यणः नाम तत् अधीते कठेन प्रोक्तम् अधीते
एकवारं तु कठेन प्रोक्तम् इत्येतस्मिन् अर्थे यः प्रत्ययः आगतः तस्य लोपः जातः केन, तस्य लुक् जातः केन, कठचरकार लुक्। इदानीं कठेन प्रोक्तं कठं, कलापेन प्रोक्तं कलापम्, एवं खलु। तत् कठम् अधीते, तत् कलापं च अधीते इत्येतस्मिन् अर्थे पुनः तदधीते तदवेद इत्यनेन सूत्रेण अण् भवति। सम्यक् तस्यापि प्रोक्ता लुक् इत्यनेन लुक् भवति। किं कठकलाप इत्येव अवशिष्यते अन्ततः। ततः स्त्रीत्वविवक्षायां ङीष् भवति। कठी कलापी, तर्हि पश्यन्तु शाखाध्येत्र्यः स्त्रियः भवन्ति इति एतेन ज्ञायते। कः वदति स्त्रीभिः वेदः न पठनीयः? व्याकरणशास्त्रं तत्र प्रमाणं भवति। समीचीनम्। ततः अग्रे उच्यते चरणविषये उदाहरणान्तरमाह इति। चरणविषये कठीकलापी इति पठितं खलु। इदानीम् उदाहरणान्तरम् इतोपि उदाहरणं प्रस्तौति। बफ्रुचीति इति कथयति। बहवः ऋचः अध्येयाः यस्याः इति विग्रहः। पश्यन्तु, ऋग्वेदानाम् अपि महिलाः अध्येत्र्यः भवन्ति इति एतेन ज्ञायते। कथयति विग्रहः। ऋक्पूरब्धुः पथामानक्षे अनृच बह्वचावध्येतर्येव इत्यकारः। नाम एतत् सूत्रद्वयेन तत्र अ इति प्रत्ययः भवति। बहुरिच् बफ्रुच् येन भवति, तथा अप्रत्ययः भवति। बफ्रुचा इति शब्दः सिद्धः भवति। सः अप्रत्ययः समासान्तः भवति। एवं खलु। बफ्रुचा इति भवति। बफ्रुचा इत्यस्मात् कथयति ततो ङीष् नाम जातिलक्षणः ङीष् भवति। बफ्रुची इति सिद्धं भवति। कथयति पुराकल्पे तु नारीणां मौञ्जीबन्धनमिष्यते अध्यापनं च वेदानां सावित्रीवचनं तथा। एवं खलु। नाम पूर्वं नारीणां मौञ्जीबन्धनं नाम उपनयनसंस्कारवत् संस्कारः भवति स्म। अध्यापनं च वेदानाम् अध्यापनं कुर्वन्ति स्म। सावित्रीवचनं गायत्रीपाठं च कुर्वन्ति स्म इति यमादिस्मृतिः। तर्हि पुरा कुर्वन्ति स्म, तर्हि अधुना किं भवितुं नार्हति वा? नूनं भवति। यदि आचारवती स्त्री अस्ति तर्हि नूनं सापि अत्र प्रवृत्तिं कर्तुम् अर्हति, निषेधः नास्ति। यथा पुरुषः पुरा आसीत् अधुनापि वर्तते, तद्वत् नारी पुरा आसीत् अधुनापि अस्ति। यथा पुरा विद्यमानस्य पुरुषस्य वेदाधिकारः अधुना वर्तते, तद्वत् नार्याः अपि अस्त्येव इत्येव। ये तु प्रतिपादयन्ति नास्ति इति तेभ्यः महद्भ्यः नमः। अस्तु। नाम तथा न प्रतिपादनीयम् इति, भेदः न कर्तव्यः इति तावदेव। अस्तु। इदानीम् अग्रे कथयति ननु लिङ्गानाञ्चन सर्वभाक् इति गोत्रञ्च चरणैः सह इति जातिलक्षणे ब्राह्मणी इति परित्यज्य वृषली औपगवी इत्येवं कुतः उदाहृतम्? मानव इत्यत आह ब्राह्मणी इत्यत्र मूले ब्राह्मणी इत्यत्र तु शारङ्गरवादिपाठात् ङीनाङीष् बाध्यते इति कथयति। ब्रह्मणः अपत्यमित्यर्थे तस्यापत्यमित्यणि ब्राह्मो जातो इति लोपाभावे अग्रे पठिष्यते इदं ब्राह्मो जातो इति आदिवृद्धौ ब्राह्मणशब्दः। एवं खलु। आदिवृद्धौ सत्यां ब्राह्मणशब्दो भवति। वा न वा? कथयति स्त्रियां तु जातिलक्षणं ङीषं बाधित्वा शारङ्गरवाद्यो ङीनिति ङीन् शारङ्गरवादिगणे तत्पाठस्य निरवकाशत्वादिति भावः। जातिलक्षणः एव, परन्तु ङीन् भवति, स्वरे भेदः भवति। एवं खलु। कथयति तदेवं जातिस्वरूपम् उक्त्वा ङीष् विधौ तद्ग्रहणस्य प्रयोजनं पृच्छति। एवं खलु। जातिस्वरूपम् उक्त्वा ङीष् विधौ तद्ग्रहणस्य प्रयोजनं पृच्छति। जातेः किमिति मुण्डा। एवं खलु।
मुण्डत्वं नाम विलुप्तसर्वकेशत्वं, तत्तु नाकृतिव्यङ्ग्यम्, आकृत्या न वेद्यते। केशदशायामपि तदाकृतेः सत्त्वात्, नाम मुण्डस्तु केशदशायामपि भवत्येव। नापि लिङ्गानाञ्च इति लक्षितं, नाम द्वितीयं लक्षणं यद् वर्तते तेनापि न भवति। कुतः? सर्वलिङ्गत्वात्, नाम विशेष्यनिघ्नत्वं तस्य भवति, सर्वस्मिन् लिङ्गे तद्भवति। नापि गोत्रचरणान्तर्भूतं, गोत्रञ्च चरणैः सह इति यदुक्तं तत्रापि अन्तर्भावः नास्ति। अतो न जातिरिति भावः, अतः जातिः न भवति। जातित्वं नास्ति इति कृत्वा स्त्रीत्वविवक्षायां ङीषपि न भवति, परन्तु टावेव भवति इति भावः। अतः मुण्डा इत्येव भवति इति भावः। एवं खलु? तथा अग्रे कथयति, अस्त्रीविषयात् किं बलाका, जातेरस्त्रीविषयादयोपधात् इत्यत्र उक्तं खलु। कथयति, विषयग्रहणलभ्यं नियतत्वं प्रवेश्य अनियतस्त्रीलिङ्गात् इति किमर्थम् इत्यर्थः। अनियतस्त्रीलिङ्गत्वमिति कुतः उच्यते? जातेरस्त्रीविषयात्, विषयग्रहणलभ्यं नियतत्वं प्रवेश्य, एवं खलु। अनियतस्त्रीलिङ्गात्, अनियतस्त्रीलिङ्गात् अस्त्रीविषयात् इति कुतः इति भावः। तर्हि विषयग्रहणलभ्यं नियतत्वं प्रवेश्य, क्व सूत्रे वा? विषयग्रहणं सूत्रे कृतमस्ति खलु, जातेरस्त्रीविषयात् इति। अनियतस्त्रीलिङ्गात् इति कुतः? तत्र नित्यतया स्त्रीलिङ्गे न भवतु इति कुतः उच्यते इति कथयति। बलाका, कथयति पक्षीवर्गे बलाका बिसकण्ठिका इत्यमरः। बलाकात्वस्य आकृतिव्यङ्ग्यतया जातित्वे अपि नित्यस्त्रीलिङ्गत्वान् न ङीष् इत्यर्थः। नाम जातित्वमस्ति परन्तु नित्यस्त्रीलिङ्गत्वम् अस्ति इति कृत्वा ङीष् न भवति इति भावः। यद्यपि बलां कायति इति यौगिकत्वे त्रिलिङ्गत्वमस्ति, नाम यौगिकत्वं यदि स्वीकुर्मः, व्युत्पादयामः यदि अत्र, तर्हि त्रिलिङ्गत्वं विशेषे निघ्नत्वं भवति। तथापि प्रवृत्तिनिमित्तैक्ये स्त्रीलिङ्ग अन्यलिङ्गरहितभिन्नात् इत्यर्थो विवक्षितः इति न दोषः। जातिविशेषे नियतस्त्रीलिङ्गत्वात्, नाम जातिविशेषे तु अस्य शब्दस्य नियतस्त्रीलिङ्गत्वमेव वर्तते इति भावः खलु। कथयति, भाष्ये तु अनियतस्त्रीलिङ्गत्वम् अङ्गीकृत्य अजातित्वात् टाबिति समाहितम्। एवं खलु, नाम अजातित्वात् टापि भवति इति भावः। तर्हि अत्र बलाका इत्यत्रापि अजातित्वात् टाबेव खलु वक्तव्यः इत्यस्ति। अग्रे किं कथयति, अयोपधात् इति किं? क्षत्रिया, क्षत्रियी इति मया पूर्वम् उक्तं खलु, न तन्न भवति, क्षत्रिया इत्येव भवति। यतो योपधत्वं तस्य वर्तते। कथयति, लिङ्गानाञ्चन सर्वभाग इति जातिलक्षणसत्त्वेपि, नाम जातिलक्षणत्वम् अत्र गम्यते, तथापि योपधत्वान् न ङीष् इति भावः। नाम योपधत्वं तस्य वर्तते इति कृत्वा ङीष् न भवति इत्युच्यते। अतः क्षत्रिया इति भवति, न तु क्षत्रियी इति भवति। यकारः उपधावर्णः वर्तते, अतः एवं खलु। इदानीम् अत्र अग्रे वार्तिकम् अस्ति। वार्तिकं वर्तते एवं, कथं व्याख्याता इङ्गितं करोतु। योपधः प्रतिषेधे हयगवयेति मूले उक्तं। योपधः प्रतिषेधे हयगवयमुकय मनुष्यमत्स्यानामप्रतिषेधः इति। कोऽर्थः? व्याख्याता कथयति, वार्तिकमिदं हयादिनां योपधत्वेपि ङीष्वाच्यः इत्यर्थः। योपधः प्रतिषेधे, नाम
योपधानां योपदेभ्यः जातिवाचकेभ्यः ङीष् न भवति इत्युक्तं खलु। अयोपधात् इति वचनं कृत्वा मानव। तर्हि सर्वेभ्यः योपदेभ्यः तथा न। योपधप्रतिषेधे, योपधानां प्रतिषेधे, कस्य प्रतिषेधे? ङीषः प्रतिषेधे, तस्य प्रसङ्गः अत्र। अतः हयश्च गवयश्च मुकयश्च मनुष्यश्च मत्स्यश्च। हयगवयमुकय मनुष्यमत्स्याः तेषां हयगवयमुकयमनुष्यमत्स्यानाम् अप्रतिषेधः, न प्रतिषेधः, न प्रतिषेधः, अप्रतिषेधः। प्रतिषेधः न वक्तव्यः। एतेभ्यः ङीष् भवतु इति भावः। एवं खलु। है इति मूले उच्यते। है अश्वा प्रसिद्धा इति। गवयी नाम जातित्वे सति स्त्रियां तत्र ङीष् भवति अत्र इति भावः। गवयी कथयति गोसदृशचतुष्पात् जातिविशेषः। मुकयी चतुष्पात् जातिविशेषः। तदेव नाम हय गवय मुकय इति त्रिभ्यः एतेभ्यः ङीष् प्रत्ययः भवति वार्तिके निषेधस्य निषेधः कारणात्। नाम ङीषः प्रवृत्तिः भवत्येव इति भावः। एवं खलु। ततः अग्रे कथयति हल इति हलस्तद्धितस्य इति कथयति खलु। मनुषी इत्येतस्य विषये कथयति हलस्तद्धितस्य इति लोपप्रवृत्तये यकारस्य तद्धितावयवत्वं दर्शयितुमाह मनोर्जातावञ्यतौ शुक्च इति सूत्रम् अग्रे पठिष्यते। कथयति तद्धिताधिकारे अपत्याधिकारस्थमिदं सूत्रम्। मनुशब्दात् अन्यतौ प्रत्ययौ स्तः प्रकृतेः शुक् च प्रकृतिप्रत्ययसमुदायेन जातौ गम्यायाम् इत्यर्थः इति तदर्थः इति तस्य सूत्रस्य अर्थः भवति। तर्हि मनु यत् प्रत्ययपक्षे मनु य ऐ अपि भवति, तत्र मानुषः इति रूपं भवति। अत्र तु मनु य षुगागमश्च मनु इत्यस्य मनुष् य मनुष्या इति भवति। सम्यक्। मनुष्य ङीष् सम्यक्। हलस्तद्धितस्य इत्यनेन यकारस्य लोपः भवति। मनु मनुष् इ यस्य इत्यनेन अलोपः मनुष् इ मनुषी इति रूपं भवति। सम्यक्। स्त्रीत्वविवक्षायाम् जातिवाचकात् मनुष्य इति शब्दात् इति भावः। सम्यक्। अग्रे कथयति मत्स्यस्य ङामिति। पूर्वम् इदं सूत्रं पठितमासीत्, वार्तिकं पठितमासीत् खलु। तस्य उदाहरणमत्र चर्च्यते अधुना। कथयति सूर्यतिष्यागस्य मत्स्यानाम् इत्यादिसूत्रं पठितं खलु पूर्वम्। इति सूत्रे वार्तिकमिदं मत्स्यस्य अवयवस्य यकारस्य लोपः स्यात् ङाम् एव इति नियमार्थमिदं मत्सी इति भवति। कथयति ङीषि अर्थात् मत्स्यशब्दात् ङीष् भवति। मत्स्य ई यकारलोपः सूर्यतिष्यागस्य मत्स्यानां य उपधायाः इत्यनेन मत्स् ई कथयति आदौ तथैव तिष्ठति खलु। मत्स ई कथयति यस्येति च मत्स् ई इति लोपः इति भावः। ङां किं मात्स्योऽवतारः एवं खलु। तत्र ङां परतः एव यलोपः भवति। यदि ङी परतः न भवति तदा तु अणि सति मात्स्यः इति भवति। तत्र यलोपः न भवति इति भावः। तत्र मात्स्यः इत्येव तत्र प्रयोगः भवति इति भावः। सम्यक्। इति पूर्वं पठितस्य वार्तिकस्य उदाहरणम् अधुना प्रदत्तं, तत्र न प्रदत्तमासीत्। तत्र यतोहि तस्य उचितं स्थलम् अत्र वर्तते इति कृत्वा अत्रैव आगत्य इदम् उक्तं। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे एतेषु च वार्तिकेषु भवति। अग्रिमं सूत्रम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे एषः 34 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।